ఈరోజు బీటీఎస్ స్టూడెంట్స్ తెనాలి మండలం, గుంటూరు జిల్లా తెనాలి మండలం అంగలకుదురు విద్యార్థులు చేసిన 12వ అధ్యాయం. బాలా స్టార్ట్ చేయమ్మా. పేరు బాలనాగ మల్లేశ్వరి. మా అమ్మ పేరు క్రాంతి. మా నాన్న పేరు లక్ష్మీనారాయణ. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత ద్వాదశోऽధ్యాయः. భక్తి యోగः. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. శ్రీభగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాః ते मे युक्ततमा मताः. यत्त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्ये हृदयग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकतरः तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि तदिदुःखं देहवद्भिरवाप्यते. एति सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन माध्यायन्त उपासते तेषामहं समुद्धर्ता संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशय निवस्यसि मय्येव अत बुद्धं न संशयः अत चित्तं समादातुं न शक्यते मयि स्थिरम् अभ्यासयोगेन ततः मामिप्राप्तुं धनञ्जय अभ्यासेभ्यसमर्थोऽसि मत्कर्म परमो भव अतद्धमपि कर्माणि त्वं सिद्धिमवाप्स्यसि अदैतदप्यशक्तोऽसि कर्तुं मद्योगमस्तः सर्वकर्मफलत्यागं तथा कुर्यादात्मवान् तो ज्ञानमभ्यासात् ज्ञानाज्ञानं शिष्यते ज्ञानात् कर्मफलत्यागः त्यागः शान्तिरपैशुनम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टा सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो च यः हर्षामर्षभयोद्वेगैः मुक्तो यश्च स मे प्रियः अनपेक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी मद्भक्तः स मे प्रियः प्रियो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति परित्यागी भक्तिमान् स मे प्रियः समच्छत्रौ च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः एतदन्यामृतमिदं यदोक्तं पर्युपासते श्रद्धदानामत्परमाः भक्तास्तेऽतीव मे प्रियः. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे अर्जुनसंवादे భక్తి యోగో నామ ద్వాదశోధ్యాయః. నా పేరు మణికంఠ. నాన్న పేరు గోపి. నా పేరు మణికంఠ. నాన్న పేరు గోపి. నా పేరు గంగ. మా టీచర్ పేరు అనురాధ మేడం. నేను ఇప్పుడు 12th చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత ద్వాదశోధ్యాయः.
भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये तास्त्वां पर्युपासते ते चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो मे मां ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं परिभाषते सर्वत्र गमचिन्त्यं च तस्तमचलं ध्रुवं संनियम् रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरैतेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन या अनन्येनैव योगेन ध्यायन्तौ भासते तेषामहं समुद्धर्ता संसारसागरात् भवामि न चिरात्पाता या वेक्षितचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशय वसिष्यसि मय्येव दौद्धं न संशयः हतचित्तं समादातुं शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः अभ्यासं धनञ्जय अभ्यासेन कर्म परमो भव अनन्तमपि कर्माणि संसिद्धिमवाप्स्यसि अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः मन्भक्तः स मे प्रियः अनपेक्षः सुचिर्दक्षः यस्मान्नो द्विजते लोकः कान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः तो यस्य स मे प्रियः अनपेक्षः सुचिर्दक्षः उदासीनो गतव्यदः सर्वारम्भपरित्यागी भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि सति न कांसति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः समच्छिद्रौ च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनेषु तो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् यः स मे प्रियः भक्तिमान् मे प्रियो नरः हेतुदं यामृतमिदं सम्परिभासते श्रद्धानामत्परमाः भक्तास्ते तीयो मे प्रियः तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। నా పేరు జాహ్నవి. మా నాన్న పేరు నాగేశ్వరరావు. మా అమ్మ పేరు నాగవర్ధిని. మా మా టీచర్ పేరు అనురాధ మేడం. నేను అంగల్ హై స్కూల్లో చదువుతున్నాను. ఇప్పుడు 12th చాప్టర్ చెప్తున్నాను. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్ భగవద్గీత అథ ద్వాదశోऽధ్యాయः భక్తియోగः. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदत्स्व
मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादातुं न शक्नोषि न मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेभ्यसनक्तोऽसि अभ्यासे మత్కర్మ పర मत्कर्म मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगं कर्तुं मद्योगमाश्रितः सर्वकर्मफलः कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते सर्व ధ్యానాత్ కర్మ ध्यानात् त्यागाश्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुख क्षमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयान् यतात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिः यो मद्भक्तः समे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः तो यः स च मे प्रियः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यदः सर्वारम्भपरित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यसि न द्वेष्टि न शोचति न काङ्क्षसि शुभारंभ परित्यागी శుభాశుభ పరిత్యాగి शुभाशुभ परित्यागी भक्तिमान् यः स मे प्रियः समशत्रौ च मित्रौ च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेत अनिकेत अनिकेतस्थितर्मतिः भक्तिमान् यः स मे प्रियः భక్తిమాన్ మే ప్రియోన్ भक्तिमान् मे प्रियो केतु धन्यामृतम् इदम् यदोक्तं पर्युपासते श्रद्धदाना मत्परमाः भक्तास्तोतीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः Thank you. పిటిఎస్ స్టూడెంట్స్ చేసిన 12వ అధ్యాయం. మంగళకుదురు టీచర్, అనురాధ టీచర్.